श्रीमहागौरीस्तोत्रम्। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट्। पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो। कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं। पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं। पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं। पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्त कपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयनिवारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मा ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मा सर्ववदनो। इति श्रीदेवी महागौरी स्तोत्रम् एवं कवचं सम्पूर्णम्।